प्रीत्यर्थम् आदित्यादिवग्रदेवता प्रसादसिद्ध्यर्थम् आदित्यादिवग्रनमस्कारान् करिष्ये। ॐ आसत्येन रजसा वर्तमानो निवेशेन धम्मट्टेन च हिरण्येन सहितादशेन देवो याजको न विपश्यन् अग्निं दूतं रडीमहे होतादं विश्ववेदसम् अस्य यज्ञस्य सुकृतम् येषामीशे पशुपतेः पशूनां चतुष्पदा उचतद्विपदा निष्क्रीतो यज्ञं भागमेतुराय स्पोषा यजमानस्य दन्तो ॐ मणिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। ॐ आप्याय स्वसमेतुदे विश्वतस्त्वमृष्ण्यं भवावाजस्य संगते अप्सु मे सोमो अभ्रैरन्तर्विश्वान् भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमाय सैदानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी भवोषि सहस्राक्षर पदमे व्योमन् ॐ मणिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः। ॐ अग्निर्मूर्ध्नादिवः ककुः पतिः पृथिव्या अयम् अपागुं रेदागुं सृजिन्मते सोना पृथिवी भवान् रक्षदा निवेशनि यच्छान्नस्य न सप्रथा आह चेच्छस्य पटिना वयगुम् इतेनेव जयासि कामश्वं पोष इत्नासनो वृदादीदृशे ॐ मणिदेवता प्रत्यधिदेवता सहिताय अंगारकाय नमः। ॐ उद्भुद्य स्वाग्ने प्रचिताग्रहेण मिष्टा पूर्ते सुगं सुजेदामयं च पुनः कृण्वग्गुस्वापि तदं युवानमन्वाटागुं शीत्रैदण्डुमेतम् इदं विष्णुर्विचक्रमेते धानिरदे पदं समूढस्य पागुं सुदे कृष्णो ललाटमसि विष्णो ओः पृष्ठमसि विष्णोस्त्यन्यत्रे एस्थो विष्णोस्यूरसि विष्णो ओढ्वमसि वैष्णवमसि विष्णवे त्वा ॐ मणिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः। ॐ बृहस्पते अधियदर्यो अधा आधिमद्दिवादि कटुमज्जनेषु यद्दीदयच्च वसच्च प्रजात तस्मात् कविनन्दे हिजत्रम् इन्द्रमरुत्वय वाहि सोमै यथा सार्याते अभिवस्तुतस्य तव प्रणीति तव शूरः शर्मन्ना विवासन्ति कवयस्वज्ञाः ब्रह्मज्ञानं प्रथमं पुरस्ताद्विषीमतस्सुर्चोवेन आवह सबुज्ञा उपमा अस्य विष्ठा सतष्टयोन्मसदष्टविवः ॐ मणिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः। ॐ रवशुक्राय भानवे फलद्गं हव्यं मतिं चाग्नये सुभूतं यो दैव्यानि मानुषाजरोगुंषि अन्तर्विश्वानि विद्मनाधिगाति इन्द्राणि मासु नादिषु सुपत्नी महमश्रवं नः यस्यापनञ्जन चदसामरते पतिः इन्द्रं वा विश्वतस्पति वामहे जनेभ्यः अस्माकमस्तु केवलः। ॐ मणिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः। ॐ तन्नो देवीर्भिष्टयापो भवन्तु प्रीतये संयोलभिस्तवन्तु नः प्रजापतेन त्वदेतान्यन्यो विश्वाजालानि बलिता बभूव तत्कामास्ते धूमस्तन्नोऽस्तु वेगस्यामपटयोदयीनां मह्यमः प्रस्तनमाहि सीदाङ्गिरो विश्वं विदानः आर्गामन्त्रा आह कविशस्ता वहन्त्वेनाराजन हविषामादेस्स ॐ मणिदेवता प्रत्यधिदेवता सहिताय शनेश्वराय नमः। ॐ कयानश्चेत्र आभूर्भूति सदा वृद्धसका कया सरिष्टया वृता आयङ्गौ कृष्णिलक्रमीडसनन्मातरं पुनः विदलं च प्रयुन्सुवः त्रिगुंशत् यत्ते देवनिर्जिदाभवन्ददामग्रीवासैचर्यम् इदन्ते तद्दृश्याम्यायुषो न मध्याधता जीवः पितुमन्ते अमुक्तः ॐ मणिदेवता प्रत्यधिदेवता सहिताय लाहवे नमः। ॐ केतुकृण्णन्न केतवे पेशो मर्या पेशसे संसद्विरजायताः ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां सेनो रुद्रा नागस्वतिर्वनान् सोमः पवित्रमट्टेति देवन तदिच्चित्रं चितयन्तमस्मै चित्रक्षत्रचित्रतमं मयोधअं चन्द्रं रयिं पुरवीदं बृहन्तं चन्द्रचन्द्राभिर्गृहते युवस्व ॐ मणिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः। ॐ आदित्यादिनवग्रहदेवताभ्यो नमो नमः। ॐ शान्ति शान्ति शान्तिः। ॐ
ॐ श्रीगुरुभ्यो नमः हरिः ॐ